प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तिः यस्य द्विरदवक्त्राद्या पारिषद्या परच्छदं विघ्नं निघ्नन्ति सततं विक्षश्रेणं नमामि नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं चराचराचरं वन्दे सुखदातं तपोनिधिम् उसका पासवर्ड डालना है। व्यासरूपाय विष्णवे नमो वैष्णवे वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सर्वैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः शरशान्तरमं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्यापेकं परायणम् सुवन्तकं कमर्चन्तः प्राप्नुयुर्मानवा शुभम् को धर्म सर्वधर्माणां भवतः परमो मतः किञ्जमन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीविष्णुवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् सुनाम सहस्रेण पुरुषशतकोटितः तमेव चातये नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुरन्नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्दितं सर्वदुःखाविमोहयेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतोद्भवम् एष मे सर्वधर्माणां जगतमो मतः यद्भक्त्या पुण्डरीकाक्षं समेलज्जेन सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्कर्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो यः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेवैव क्षये तस्य लोकपरायणस्य जगन्नाथस्य भूमते विष्णोर्नाम सहस्रं मे शृणुभावयामहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः तद्गोनुष्यतु तथा देवो भगवान् देवकीसुतः अहङ्कारानुसुलभो बीजं शक्तिर्देवकी नन्दनः त्रिसामाधुर्यं तस्य शान्तिर्देवी विजये विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् श्रीवेदव्यासो भगवानिः अनुष्टुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुभवो भानुर्बीजं देवकी नन्दन षष्ठेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खवृन्नङ्गकी शक्तिः सार्वधन्वा गदाधरैर्यस्त्रं रथाङ्गवाणि अशोभिर्नेत्रं सामगस्वामेति कवचम् आनन्दपरब्रह्मेति योनिः ऋतुस्वर्शनकालैर्बद्धः श्रीविश्वरूपैति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपेयोगः निरोधन्वत्प्रदेशे शुचिमणिविलसत्सहितते मौक्तिकानाम् आयाचुक्तासनस्तस्फटिकमणिविहैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरभ्रैरचिनैरुक्तमीयूषवक्षैः आनन्दीनपुनीयादरिनगरदाशकवाणिर्मुकुन्दः भूपालो यस्य नाभिर्वेदसकलजलसूर्यो च नेत्रे करुणावाचा शिरोर्धमुखमभिधर्मो यस्य वास्तेयमग्निः अङ्गस्थं यस्य विश्वं सुरनरभगोभिदन्तस्वदैत्यैः चित्रं प्रक्रम्यतेतं त्रिभुवनवपुषं विष्णुमेशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कालनयनं योगिविद्यानगम्यं मध्ये विष्णुं भवभयहरं सर्वलोकैकनाथं
मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायदाशं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूपते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्करकर्मशरीरकुण्डलं सपीतवस्त्रं सजीवेक्षणं सकारवक्षस्थलोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमबुधश्यामम् आयताक्षमलश्रुतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय ॐ विष्णवे नमः हरिः ओम् विष्णुप्रशक्तारो भूतभव्यमहत्प्रभो भूतगृद्भूतविद्वादो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भूतानां परमात्मनि अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविदाम्येन प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानभूतादिव्यः सम्भवो भावनो भक्ता प्रभवः प्रभुरीश्वरः स्वयंभो शम्भुरादित्य पुष्कराक्षो महासनः अनादिनिरोधाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मनःप्रभुः विश्वकर्मा मनुस्पृष्ट सविशर्षविरोद्रवः आराध्यशास्त्रकृष्णो योगिनाक्षगतः प्रबोधलक्ष्मबुद्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धर्मी मेधावी विक्रमक्रमः अनुत्तमो सदादर्शः प्रज्ञात्मवान् सुरेश शरणं सर्वाधीश्वरेता प्रजापवः अहस्संवत्सरो व्यायः प्रत्ययसर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वाभिरक्षितः वृषाकविरवीणात्मा सर्वयोगविनिष्ठः अगसुवसुमनः सत्यः समात्मा समिनस्तमः आमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भूष्यामः प्रभुर्षयोनिशुचिश्रवः अमृतशास्त्रस्थानो वरारो भो महाकवः सर्वलक्षणविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः रोधाध्यक्षो धर्माध्यक्षः प्रधानः चतुर्भ्योः चतुर्दंशश्चतुर्भ्यः राजेशभोजनभोक्ता स विष्णुर्जगदान्यः अनघोर्य योगेता विश्वयोनिर्गुणवसो उपेन्द्रो वामनः प्रांशो ममो चक्षुतिरोचनः अतीन्द्रशङ्करः सर्वो धृतात्मानेनो नमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महासाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः हरिदेशवश्रीमान् मे आत्मा महेश्वासो मयि भक्ता श्रीनिवासः सदाङ्गतिः हरिरुद्धः सदानन्दो गोविन्दो गोविन्दापतिः हरिचेतमनोहं तत्त्वमनोजगोत्तमः हिरण्यनाथस्तथा पद्मनाभः प्रजापतिः अमृतो सर्वदुःखसदाकाशनिवासिनः हरो दुर्मशनशास्त्रात्मा सुरारिः गुरुर्मृतबोधाम सत्यसत्यपराक्रमः निमिषो निमिषस्वती वाचस्वतीर्दयतिः अग्रणीकामणि श्रीमान् न्यायो नेतामहीनः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निरुक्तात्मा संवृतः सम्भ्रमज्ञनः महासंवर्षोरणीय निरोधरणीकरः सुप्रसाद प्रसन्नात्मा विश्वदिग्विजभुग्विभुः सत्यत्यागस्कप्रसादोत्तमनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टशिक्षिः सिद्धार्थसिद्धसङ्कल्पसिद्धिसाधनः उषाही विषयो विष्णुर्भगवद्वांशोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुरोगसरोगाग्नि महेन्द्रो वस्तुः नैकयोगो बृहद्योगः श्रीविष्णुप्रकाशनः ओजस्तेजो विविधप्रकाशात्मवन्दावनः सिद्धदक्षराक्षरो मन्दशहरां सुमहस्तरभिः अमरां सुरभोपानो श्रीविष्णुश्रेष्ठः औषधं जगच्चेतो सत्यधर्मपराक्रमः भूतभव्यभवनाथपवनपावनः कामकामपदप्रभुः युगालेखयुगावद्रो नेकमायो महाशनः अदृश्यो व्यक्तरूपश्च सर्वसविधनन्दजिते
पुरुषो विशिष्य विशेष क्षणदीन विशोभनः क्रोधः क्रोधकृत्कर्ता विश्वभावन्महीधरः अच्युतप्रतितप्राण प्राणलोभासमान्यः अपारधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः सन्नसन्नधरोदयो वरदो वायुवाहनः वासुदेवो बृहत्पाणो आदिदेवः पुरन्दरः अशोकश्चारणश्चारः शोधशोधेश्वरः अनुकूलकथावर्तपद्मीपद्मनिवेक्षणः पद्मनाभोरुद्राक्ष पद्मगर्भशरीरमध्यम् अनन्यगद्धो वृद्धात्मा महाक्षोगणः अतिलक्षणो भीमन् मणियज्ञोऽभिमणिः कल्पलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्चयः विक्षरोहितो मार्गो हेतो दामोदरसः महीधरो महाभागो वेगवानविनाशनः उद्भवः गोवणो देव श्रीधरपरमेश्वरः करणं कारणं कर्ता विकर्ता गमनोभवः व्यवसायो व्यवस्थानः संसारस्थानो गृहः फलद्वीपस्पष्टसृष्टपुष्टविवेक्षणः रामो विरामो विरजो मार्गो नेयो नेयः वीरशक्तिनाशेषो धर्मो धर्मविमुक्तमः वैकुण्ठः पुरुषप्राण प्राणद प्रणवप्रदुः शत्रुघ्नो व्याप्तो वायुरदोषजः ऋतुसुदर्शनकाल परिवेशीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अन्यस्मिन्नश्चरिष्ठो धर्मयोगो महामगः नक्षत्रीक्षमः यज्ञयुद्धो महेयस्य ततोस्तत्रं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानोत्तमम् सुहृदः सुमुखः सूक्ष्मः सुबोधः सुफलः सुवेद मनोहरो जिगत्क्रोधो वीरभावज्ञानः स्थापनस्तोषो व्यापी नैकात्मानेकधर्मतेः वत्सरोवत्सरोवत्सीरत्नगर्भोधयेश्वरः ततोन्धर्मगर्भर्ति चरमक्षरम् अभिज्ञाता सहस्रात्मविधाता कृतलक्षणः गमन्येन सत्त्वस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो देवोक्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमोपनभस्सोमः पुरुषत्वसत्तमः विनयो देहसत्यसन्तो दाशाढ्यस्तात्वतामतिः जीवो विनीतदासाक्षी मुकुन्दो विनविक्रमः अम्भोदधिरनन्दात्मा महोदतिशयोऽन्तकः अरो महात्म्यः स्वाभाव्यो विद्याविद्याप्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मात्रिविक्रमः महर्षिकव्याचार्य कृतज्ञोनिधिपतिः त्रिपदसृष्टाध्यक्षो महाशृङ्गकृतानुविदः महावराहो गोविन्दः श्रीहरिकनकाङ्गदिः भक्तो कबीरो गहनो गुप्तशकरगदाधरः वेदास्ताम्भोजितकृष्णो दृढसङ्कर्षणोऽंशः करुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी परमादिहरायुधः आदित्यो ज्योतिरादित्य सहिष्णुतमः सुधन्वाखण्डपरशुद्धारुणो दरुणप्रदः दिव्यश्रेष्ठव्यासो वाचस्पतियोनिजः श्यामासामयश्याम निर्वाणं वेषजं विषये सन्न्यासशान्यो निष्ठा शान्तिपरायणम् शुभाङ्गं शान्तिलक्ष्मणः गोविन्दो गोपदेवोक्ता वृषभाक्षप्रियः अनयोक्तिर्वृतात्मा संक्षेप्ताक्षेमशिवः श्रीवत्सवक्षः श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीवामनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः अक्षरसंगतानन्दो ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सविधिस्नस्पृशः भूयेन्द्रः महीशशास्त्रस्थिरः भूषो भूषणो भोगे विश्वभ्रस्वगणाशनः अर्चिष्मानक्षिणकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिहतः विक्रमः कालनेमिः वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशवः हरिः कामदेवः कामबालः कामी कालवृन्दावनः अनिर्देशः विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मविद्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महात्मा महातेजा महोदरः महाक्रतो महायज्ञो महायज्ञो महाहविः सव्यसौर्यसौर्यबुद्धिस्तोतारप्रियः पूर्णपूर्णः पुण्यः पुण्यकीर्तनामयः मनोजवशेखरो वशेखरावसप्रदः वसप्रदो वासुदेवो वसप्रसन्नाहविः
सद्गति सत्सति सत्ता सद्बोधि सत्परायणः सूरसेनो यदुष्टेश सन्निवासस्यामनः भूतावासो वासुदेव सर्वासनयो नरः दर्पः दर्पदो दत्तो दुष्टरोधापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति नमो शिवान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनैकसमकर्त्री यत्तत्परमनुत्तमम् लोकबन्धो लोकनाथो माधवो भक्तवत्सलः सुभद्रमो हेमाङ्गो वराहस्वजनान्दनी वीरः विषमशून्यो रुद्रशीलसदृशः अमानीमानदो मान्यो लोकस्वामी लोकवेद श्रीरामेण सोदर्य सत्यवेदाधराधरः श्रीयोगो विजय सर्वशस्त्रधारः करणो व्यग्रो नैकशर्वोदारयः चतुर्मूर्ति चतुर्भाव चतुर्व्यूह चतुर्विधिः चतुरात्मा चतुर्भाव चतुर्वेदविवेकपालय समावर्तो निवृत्तात्मा दुर्जयोगुरनिक्रमः दुर्गमो दुर्गमो दुर्गो दुरावासो दुरायुधः सुभाङ्गो लोकसारङ्गः सुबन्धुस्तत्त्ववर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताकर्मः उद्भवः सुन्दरः सिद्धो रत्नलाभः सुलोचनः अर्को वाजनसंश्रिये जगतः सर्वविजयी स्वर्णकविन्दरशोभ्य सर्ववागीश्वरेश्वरः महाव्रतो महाकर्म्यो महाभूतो महानिधिः कुमुदकुन्दरकुन्दर पर्जन्यपावनो यः अमृतांशो ब्रह्मभू सर्वज्ञस्रवतोः सुलभस्फुटसिद्धः शत्रुर्यत्सत्पदावनः निरोधो दुम्बरोधस्वजानो लाभनिरोधनः सहस्राशि सहस्रशिव सप्तेधा सप्तवाहनः अमुचिन्त्यो भयकृद्भयनाशनः अनुगृहकृतस्थूलो गुणवृद्धिर्गुणो महान् अभिदर्शोपदर्शोपदर्शोपदर्शोपदर्शनः भारतकलितो योगी योगीश सर्वकामदः आश्रमश्रवणः धनुर्धरो धनुर्वेगो दण्डो दमितागमः अपराजितः सर्वसौमन्यायमूर्तिमः सत्वासार्य सत्य सत्य धर्मपरायणः अभिप्राय प्रियारोध प्रियकृत्प्रीतिवर्धनः विहाय सर्वतीर्थोपरि सुरजित्तुर्गो रविलोचनः सूर्यश्रावयोषणः अनन्तोदुर्भोज्य सुधरोनेकजप्रियः अन्यशुण्णः सदामर्षि लोकाभिष्णानमद्भुतः अनात्सनाकरत्नः कविरकविरमयः अस्ति स्वस्ति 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 दक्षिणः अरौद्रकुण्डली चक्रे विक्रमोऽत्यशासनः शब्दाधिकः शब्दसः शिशयसर्वैकरः अग्रोरप्रेशरो दक्षो दक्षिणः शमिनाकरः विद्वत्तमो वीरमयः पुण्यश्रवणकीर्तनः उत्तारणमुचिरः पुण्योत्सम्प्रदाशनः वीरः रक्षणः सम्पूर्णः परिवर्तितः अनन्तव्योपोनन्दश्रीगमनोर्भयोः यशोरवीरात्मा विधिशौचादिकोद्यः अनादेवो भो लक्ष्मी सुमीरो विरामरः जनोदयनमादेयः आधारनिर्भरायाः ऊर्ध्वसत्वदाचार प्राणदर्पणः प्रणः प्रमाणं प्राणविजय प्राणत्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरादिवः ऊर्ध्वस्वत्सरुस्तारत्वविदा प्रपितामहः यज्ञो यज्ञमभिर्यज्ञो यज्ञामो यज्ञवाहनः यज्ञं यज्ञयज्ञयज्ञ यज्ञपुर्गेशोदनः यज्ञामर्विषज्ञमुख्यमन्नमन्नादरेव च आत्मयोनि सयज्ञातो वैकानः सामगायिनः देवकीनन्दनः श्रीशापावनाशनः शङ्करुर्यचक्री शान्तधर्मावतारः तथाङ्गपाणियशोभे सर्वप्रणमायः सर्वप्रणमायो वनमाली कलीशाब्दी शक्ति चक्री नन्दनी श्रीमान्नारायणो विष्णु वासुदेवो विरक्षतो वनमाली कलीशाब्दी शक्ति चक्री नन्दनी श्रीमान्नारायणो विष्णु वासुदेवो विरक्षतो वनमाली कलीशाब्दी शक्ति चक्री नन्दनी श्रीमान्नारायणो विष्णु वासुदेवो विरक्षतो वासुदेवो विरक्षतो नमैति श्रीरामकीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यज्ञं यच्चाविकलीये आशुभप्राप्यात् सोमुद्रेः च मानवः वेदान्तोराणस्य चक्षुर्योगी भवेत् वैश्वोदयसद्धस्य शास्त्रसूनाम्यात् धर्मादीक्षाप्यात् धर्मार्थादीक्षार्थमाप्यात् कामानवाप्यात् कामी प्रजादीक्षाप्यात् प्रजाः भक्तिमान्य सौदाय सर्वधर्मान् सदा
सहस्रं वासुदेवस्य नाम्नानि तत्र कीर्तयेत् यशप्राप्तो युक्तमयादिकाराणमेव च अक्षरां श्रीमोदी श्रीरामोऽत्यन्तमं नमयत्पुरुषावती वीर्यं तेजस्य विन्दति भवत्यरोगो बुद्धिमानरूपगुणान्वितः योगादेमुच्यते लोकातन्त्रोच्चेदमन्दनः अयमुच्चेदभेदसोमुच्चेदावनः पदः दुर्गायन्तरत्यासु पुरुषपुरुषोत्तमं सुवन्नाम सहस्रेण नित्यभक्तिसंयुक्तः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति धर्मसनातनम् वासुदेव भक्तानां शुभं विद्यते जन्ममृत्युजराव्याधि भयनैवोपजायते इमं सर्वं धियान सदा भक्तिसमन्वितः युधेराज्ञ भक्ताति नक्रोधो नमास्यते भवद्विगपुण्यः भक्तानां पुरुषोत्तमे योगसंक्रान्ति नक्षत्राभिषेकोन्महोदधिः वासुदेवस्य वीर्येण विदधाति महात्मनः असुरासुरगन्धर्वं प्रयच्छोदराक्षसं इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं बुद्धिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वगमानाचारप्रभवमरिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रवर्तकः श्रेयपीडो देव महाभूतानि धातः जन्ममाजन्मं चेदं जगन्नारायणोऽहं योगज्ञानदासाख्यं विद्यासिद्धादिकर्म च वेदाशास्त्रादिज्ञानं सर्वं जनार्दनाय एको विष्णुर्महद्भूतं पृथग्भूतानि महेशः लोकाज्ञापयोगानां मुक्ते विश्वरूपमयः इमं सर्वं भगवतो विष्णोः व्यासेन कीर्तितं पठेते पुरुषस्य विश्वेश्वरं देवं जगत्प्रभुवं तद्वैकीयचराचरं नदेयान्तिपराभवम् अतएयान्तिपराभवमहिमहेति अर्जुनोवाच पद्मभद्रविशालाक्ष पद्मनाभस्रोत्तमा भक्तानामनुरक्तानां भ्राता भवजनार्दनः श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोमैकेन श्लोकेन स्तुतैव न संशयः स्तुतैव न संशयो ॐ नमः इति व्यासोवाच वासनात् वासुदेवस्य वासिनपुनत्रयं सर्वभूतनि वासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच येनोपायेन गतना कृष्णो नाम सहस्रनाम पठिते नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति नमोवाच नमो सनन्दाय सहस्रनामाय सहस्रनामाय सहस्रनामे पुरुषाय सहस्रते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र वासो धनुर्धरः तत्र श्रीकृष्णो श्रीभगवानुवाच अनन्या चिन्तयन्तो मां येनापर्युपासते तेषां विद्यावियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्टानां धर्मसंस्थापनार्थाय सम्भवामि युगे आर्ताविषण्णाः गोरेषु च व्याधिषु वर्तमानाः सङ्कीर्तनारायणस्तमात्रं विमुक्तदुःखासुविमोहवर्तो कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। आपदामहत्कारं